पवित्रं पवित्रवा सर्वावस्थांगतोटविवाह समरितकुंडलिकाक्षयः सभायाभ्यंतरः शुचिः। जमणाથી અનામિકા બે વગડી વડે પહેલા આંખે પાણીનો સ્પર્શ કરવાનો, નેત્રે જલે સ્પર્શઃ કાને વર્ણે જલે સ્પર્શઃ છે માથે જડાવો, ચાર દિશામાં ફરવા। अपवित्रं पवित्रवा सर्वावस्थागतोटविवाह अस्मरितकुंडलिकाक्षयः सभायाभ्यंतरः शुचिः। पवित्रः ओम जो शांतिरान्तरिक्षगो शान्तिरापः शान्तिं पृथिवी शान्ति ब्रह्म शान्ति वनस्पतय शान्ति लोकदय शान्तिरेव शान्ति सामा शान्तिं सर्वगो शान्ति विश्वदेवः शान्ति।